जीवन गतिरनुदिनं परा तदेव गगनं सैव धरा। महाकाल पूजा स्वर ललिता कालिदास कविता कोमलता भुवनमलङ्कुरुते। उज्जयिनी जयते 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 उज्जयिनी जयते। महाकाल पूजा स्वर ललिता कालिदास कविता कोमलता भुवनमलङ्कुरुते। उज्जयिनी जयते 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 उज्जयिनी जयते। यं शैवाः समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बुद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरताः कर्मेति मीमांसकाः सोऽयं वो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः त्रैलोक्यनाथो हरिः। नमः शभाभ्यः। कालिदास संस्कृताकादम्या मध्यप्रदेश संस्कृत परिषदा समायोजितेऽस्मिन् संस्कृतकविसंवादे भवतां समेषामपि स्वागतं वन्दनम् अभिनन्दनं च वर्तते। अद्य अष्टौ कवयः स्वकीय काव्यसुधापूरितं कुम्भं गृहीत्वा अत्र उपस्थिताः काव्यामृत रसवण्टनाय। अतः तेषां समेषामपि कवीनाम् अवसरेऽस्मिन् हार्दं हार्दं स्वागतं वन्दनम् अभिनन्दनं च वर्तते। अकादम्याः एषः प्रथमः प्रयासः वर्तते यद् संस्कृतकविसंवादस्य स्वतन्त्रतया आयोजनं क्रियमाणं वर्तते। प्रायशः वर्षे वारत्रयम् अखिल भारतीयं संस्कृतकविसंवादं कालिदास संस्कृताकादमी आयोजयति। अखिल भारतीय कालिदास समारोहे, राजशेखर समारोहे, पुनः भवभूति समारोहे। एषः अभिनवः प्रयासः वर्तते यत्र कवयः समसामयिकविषयान् अधिकृत्य स्वकीय काव्यपाठं करिष्यन्ति। अतः एतदर्थम् अकादम्याः ये अधिकारिणः वर्तन्ते तत्र निदेशिका आदरणीया प्रतिभा दवे महोदया, उपनिदेशिका आदरणीया डॉक्टर योगेश्वरी फिरोजिया महोदया, सहायक निदेशकाः कार्यक्रमस्य सूत्रधाराः डॉक्टर संतोष पंड्या महोदयाः, अन्ये अकादम्याः अधिकारिणः सर्वेपि नूनमेव अभिनन्दनीयाः वर्तन्ते। अद्य अष्टौ कवयः अत्र काव्यपाठं करिष्यन्ति। ते सन्ति प्रथितयशः विख्याताः कवयः काव्यशास्त्रिणश्च अस्माकं समेषामपि परमश्रद्धेयाः जावालीपुरस्थ रानी दुर्गावती विश्वविद्यालयस्य आचार्यचराः आचार्य रहसविहारी द्विवेदी महाभागाः, शासकीय संस्कृत महाविद्यालय
भोपालस्य आचार्याः डॉक्टर लक्ष्मीनारायण पांडे महोदयाः, शासकीय संस्कृत महाविद्यालय ग्वालियरस्य आचार्याः डॉक्टर बालकृष्ण शर्मा महोदयाः, महर्षि पाणिनि संस्कृत एवं वैदिक विश्वविद्यालयस्य आचार्या डॉक्टर पूजा महोदया। अहमपि महर्षि पाणिनि संस्कृत विश्वविद्यालयतः वर्ते। अहमस्मि डॉक्टर तुलसीदास परौहा। अतः परं महर्षि महेशयोगी वैदिक विश्वविद्यालयस्य आचार्याः डॉक्टर निलिम्प त्रिपाठी महाभागाः, प्रथिताः कवयः श्री ओम प्रकाश दुबे महोदयाः, आचार्याः नित्यगोपाल कटारे महाभागाः एवं आहत्य अष्टानां कवीनाम् अत्र काव्यपाठं भविष्यति। भवन्तः सर्वेपि सादरम् अनुरुध्यन्ते। कृपया काव्यरसं सानन्देन पिबन्तु। धन्यवादः। अद्युज्जयिनी निवासो नित्य महाकाल दर्शनावसरः श्रीकालिदास कविता रसायनं चेति सौभाग्यम् महानयं प्रमोदावसरः यद् उज्जयिनीस्थ कालिदास संस्कृत अकादमी संस्थानेन सुरभाषा समाराधन तत्पराणां कवितल्लजानां कविसमवायः इदं प्रथमतया अस्मिन् वसंत समये समायोजितः। इतः पूर्वं प्रतिवर्षं कालिदास समारोहस्याङ्गत्वेन कविसमवायः समायोज्यते स्म। अकादम्याः संकल्पितं यत् प्रतिवर्षं संस्कृत कविसमवायस्य आयोजनं भवेत्। तदयं संकल्पः साकारत्वं भजते। अस्मिन् कविसमवाये भारतवर्षस्य लब्धप्रतिष्ठाः संस्कृतरचनाकाराः साम्प्रतिकयुगधर्ममनुसृत्य दृश्य श्रव्यमाध्यमेन स्वकीयकाव्यानि प्रस्तुतवन्तः। कालिदास संस्कृत अकादमी पक्षतः अस्मिन् कार्यक्रमे सहभागं कुर्वतां सर्वेषामपि महतां कविपुङ्गवानां स्वागतं व्याहरामि। अस्मिन् कविसमवाये प्रस्तुतासु रचनासु महाकविः कालिदासः ऋतुराट् वसन्तः होलिकां च कविभिः प्राधान्येन विषयीकृताः। सहोऽपि सुधीयः काव्यामृतरसास्वादाय सादरं प्रार्थ्यन्ते। अस्मिन् काव्ये वाग्देव्याः सरस्वत्याः समाराधनं मया कृतं वर्तते, तच्च प्रस्तौमि। अयि देवी मंगलकारिणी इति। अयि देवी मंगलकारिणी मम मनस्त्वं विस्तारय। अयि देवी मंगलकारिणी मम मनस्त्वं विस्तारय। अखिल वाङ्मय धारिणी निज धर्म मार्गं बोधय। अयि देवी मंगलकारिणी मम मनस्त्वं विस्तारय। विद्याप्रदायिनी शारदे सुखदे प्रमोदिनी ज्ञानदे। विद्याप्रदायिनी शारदे सुखदे प्रमोदिनी ज्ञानदे। तत्त्वबोधिनी भगवती तत्त्वबोधिनी भगवती मम क्लेशमूलं भेदय। अयि देवी मंगलकारिणी मम मनस्त्वं विस्तारय। पुण्यप्रदायिनी स्वामिनी भयभञ्जके हे पावनी। पुण्यप्रदायिनी स्वामिनी
भयभञ्जके हे पावनी आई रागद्वेषविनाशिनी पापानि त्वं हि विदारय आई देवी मङ्गलकारिणी मम मनस्त्वं विस्तारय ब्रह्माण्डव्यापिनी देवते ज्योतिर्मयी हे अद्भुते ब्रह्माण्डव्यापिनी देवते ज्योतिर्मयी हे अद्भुते आई सकल भाव प्रभाविनी आई सकल भाव प्रभाविनी जगतो विवर्तं नाशय आई देवी मङ्गलकारिणी मम मनस्त्वं विस्तारय यमनियमसिद्धिप्रदायिनी ध्यानस्थमनसः पोषिणी यमनियमसिद्धिप्रदायिनी ध्यानस्थमनसः पोषिणी वैराग्यभावोद्भाविनी वैराग्यभावोद्भाविनी कैवल्यमार्गं दर्शय आई देवी मङ्गलकारिणी मम मनस्त्वं विस्तारय आई देवी मङ्गलकारिणी। हरि ओम, नमो नमः, नमस्कारः। वसंत होलिका उत्सवे अभिलक्ष्य कालिदास अकादमी उज्जैनी द्वारा समायोजिता संस्कृत कवि समवाय कार्यक्रमे रचनाद्वयं प्रस्तूयते। अहं डॉक्टर ओम प्रकाश दुबे, सीहोरतः। रसिकं तु रंगं रचयतुरीरसिकं तु रसिकं तु रंगं रचयतुरीरसिकं तु इतः ततः कुत्र न धावयेत् इतः ततः कुत्र न धावयेत् मिलित्वा रंगं रचयतुरीरसिकं तु रसिकं तु रंगं रचयतुरीरसिकं तु नराणां वेषम् अवतारतु नराणां वेषम् अवतारतु नारीणाम् अवधारतुरीरसिकं तु रसिकं तु रंगं रचयतुरीरसिकं तु रंगकटाः पूरयतु शीघ्रं रंगकटाः पूरयतु शीघ्रं धृत्वा तम् अवगाहतुरीरसिकं तु रसिकं तु रंगं रचयतुरीरसिकं तु कुत्र कुत्र वर्ण रंगम रचनीयम अस्मिन् विषये हृदि रक्तं कपोलपाटुलं हृदि रक्तं कपोलपाटुलं केशर्याभालं रचयतुरीरसिकं तु रसिकं तु रंगं रचयतुरीरसिकं तु प्रत्यङ्गेषु अनङ्गं व्याप्तं प्रत्यङ्गेषु अनङ्गं व्याप्तं कामकामुनां पूरयतुरीरसिकं तु कामकामुनां
पूरयतुरीरसिकं तु रंगम रचयतुरीरसिकं तु। होली का अवसरे संस्कृत रसिया गीतम प्रस्तुतम। संप्रति द्वितीया रचना। झुमका नवाचार शब्द से प्रयोग है। यद्यपि कुंडलम शब्द वर्तते किंतु अत्र झुमका प्रचलितः एतदर्थ नवाचारे झुमका स्वीकृत्य एव रचना अस्ति। मम मधुरा लालसाओ झुमका माने प्रियतम। मम मधुरा लालसाओ झुमका माने प्रियतम। उज्जैनी मेलां तु सर्वं मिलन्ति। उज्जैनी मेलां तु सर्वं मिलन्ति। रसयुक्त खाद्यपेय विविधानि सन्ति। रसयुक्त खाद्यपेय विविधानि सन्ति। मधुरलावणिकं च देयं। मधुरलावणिकं च देयं। झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। नववसनाभूषणं च वाराणसी शाटिका। नववसनाभूषणं च वाराणसी शाटिका। पुष्पविविधवर्णं सुहरितानि वाटिका। पुष्पविविधवर्णं सुहरितानि वाटिका। वासन्ती गीतानि गेयं। झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। झूम झूम चुंब नृत्य गायनम उमंगम। झूम झूम चुंब नित्य गायनम उमंगम। झूम झूम चुंब नृत्य गायनम उमंगम। नवरीति प्रीत्याह प्रेरया तरंगम। प्रिय हि मंदिरे वसेयम। झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। अवसरेऽस्मिन् स्मारं स्मरणीयम्। अवसरेऽस्मिन् हि स्मारं स्मरणीयम्। तरुलतावतेव आलिङ्गनं करणीयम्। तरुलतावतेव आलिङ्गनं करणीयम्। द्वैतम् अद्वैतं भवेयम्। झुमका मानय प्रियतम। द्वैतम् अद्वैतं भवेयम्। झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। अंतिम अस्ति महाकालस्य प्रति, महाकालं प्रति। कालव्याल जंजालम सर्वविगत कालम। पूर्व जन्म जन्मांतरेषु कालव्याल जंजालम सर्वविगत कालम। नष्टं करोति कृपालं महाकालं। नष्टं करोति कृपालं महाकालं। तस्य प्रियदर्शनं विधेयं। तस्य प्रियदर्शनं विधेयं। झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। मम मधुरा लालसाओ झुमका मानय प्रियतम। धन्यवादः। नमो नमः। पुनः होलिकोत्सवे कार्यक्रमे एकं शृङ्गारगीतं श्रूयन्ताम्। वैभवं कामये न धनं कामये। केवलं कामिनी दर्शनं कामये। वैभवं कामये न धनं कामये। केवलं कामिनी दर्शनं कामये। सृष्टिकार्येण तुष्टोऽस्म्यहं यद्यपि। सृष्टिकार्येषु तुष्टोऽस्म्यहं यद्यपि।
चापि सौन्दर्य संवर्धनं कामये वैभवं कामये न धनं कामये केवलं कामिनी दर्शनं कामये। एकं दृश्यं पश्यतु। रेलयाने स्थिता उच्चशयनासने मुक्तकेशाङ्गना अस्तव्यस्तासने शोभिता तत्र सर्वाङ्गान्दोलिता शोभिता तत्र सर्वाङ्गान्दोलिता अनवरत यान परिचालनं कामये वैभवं कामये न धनं कामये केवलं कामिनी दर्शनं कामये। सैव मिलिता सड़क परिवहन वाहने पंक्तिबद्धाः वयं यात्री सम्मर्दने मम समक्षे स्थिता श्रोणिवक्षोन्नता अप्रयासाङ्गस्पर्शनं कामये वैभवं कामये। सैव दृष्टा मया अद्य नद्यास्तटे सा जलान्निर्गता भाति क्लेदितपटे दृश्यते यादृशा शाटिका लिङ्गिता दृश्यते यादृशा शाटिका लिङ्गिता तादृशं मे आलिङ्गनं कामये वैभवं कामये न धनं कामये केवलं कामिनी दर्शनं कामये। एकदा मध्यनगरे स्थिते उपवने अर्धकेशामपश्यं लतामण्डपे आङ्ग्लश्वानेन सह खेलयन्ती तदा आङ्ग्लश्वानेन सह खेलयन्ती तदा अहमपि श्वानवत् क्रीडनं कामये वैभवं कामये न धनं कामये। स्कूटियानेन गच्छति स्वकार्यालयम् अस्ति मार्गे बृहद् गत्यवरोधकम् स्कूटियानेन गच्छति स्वकार्यालयम् अस्ति मार्गे बृहद् गत्यवरोधकं दृश्यते कूर्दयन् वक्षपक्षिद्वयं पथिषु सर्वत्र अवरोधकं कामये वैभवं कामये न धनं कामये केवलं कामिनी दर्शनं कामये। कालिदास अकादमी प्रायोजिते वसंतोत्सव कार्यक्रमे एकं वसन्तगीतं श्रूयन्ताम्। सखी पावकज्वलन्तं वसन्तमागतं सखी पावकज्वलन्तं वसन्तमागतं वसन्तमागतं सखी करोतु स्वागतं सखी पावकज्वलन्तं वसन्तमागतं गुञ्जति मधुपः परिमलपुञ्जे गुञ्जति मधुपः परिमलपुञ्जे कूजति कोकिल आम्रनिकुञ्जे पतितं तरुपत्रं पुनर्नवागतं सखी पावकज्वलन्तं वसन्तमागतं चपलचञ्चलं प्रवहति पवनं चपलचञ्चलं प्रवहति पवनं यौवनतापे भवति सुहवनं यौवनतापे भवति सुहवनम् अंगे प्रत्यंगे उमंग जागृतम्
अंगे प्रत्यंगे उमंग जागृतं सखी पावक ज्वलन्तं वसन्तमागतं सरसप कुसुमं किंसुक संगे सरसप कुसुमं किंसुक संगे भाति हरित वासंती रंगे भाति हरित वासंती रंगे दृश्यते अनंगम शरीरधारितं दृश्यते अनंगम शरीरधारितं सखी पावक ज्वलन्तं वसन्तमागतं वसन्तमागतं सखी करोतु स्वागतं सखी पावक ज्वलन्तं वसन्तमागतम्। नमो नमः। न जिजीविषामः। भारतमभिधानं स्वाभिमान भावनायाः कस्याश्चन मर्यादायाः साम्प्रतं स्वकीयस्थित्यै गवेषयते पुरातनस्मृतिं स्मरणप्रयत्नो ग्रहणाति सगुणाकारं तानि च संकोचमंचन्ति जोषं रोदितु कामानि मुक्तजरायुज संचरकृते कृतज्ञतां प्रकटीकर्तु कामानि धन्यानि नः प्राक्तनगौरवाणि कतिपये प्रबुद्धब्रुवा अविवेकिनः राष्ट्रस्य वसुधां मृत्तिकायाः पृथक् कर्तुं काङ्क्षन्ति किमियं कूटकाम्या सर्वत्र हेत्वा भासदर्शिनः कोशकर्षिणः सर्वभूतहिते रतस्य तस्य राष्ट्रसमन्वकपटिनः यः श्रावयेत् कौतुकगर्भाः कथाः अद्यावधि विकाससोपानसूत्रं मुक्तिबलिदानिनाञ्च निष्कलुषचरित्रं संभवतः समे वयं वर्तमानं संवलय्य न जिजीविषामः भविष्यमभिलक्ष्य न च दिदृक्षामः न जिजीविषामः। नमो नमः। न जिजीविषामः। भारतमभिधानं स्वाभिमान भावनायाः कस्याश्चन मर्यादायाः साम्प्रतं स्वकीयस्थित्यै गवेषयते पुरातनस्मृतिं स्मरणप्रयत्नो ग्रहणाति सगुणाकारं तानि च संकोचमंचन्ति जोषं रोदितु कामानि मुक्तजरायुज संचरकृते कृतज्ञतां प्रकटीकर्तु कामानि धन्यानि नः प्राक्तनगौरवाणि कतिपये प्रबुद्धब्रुवा अविवेकिनः राष्ट्रस्य वसुधां मृत्तिकायाः पृथक् कर्तुं काङ्क्षन्ति किमियं कूटकाम्या सर्वत्र
हेत्वा भासदर्शिनः कोशकर्षिणः सर्वभूतहिते रतस्य तस्य राष्ट्रसमन्वकपटिनः यः श्रावयेत् कौतुकगर्भाः कथाः अद्यावधि विकाससोपानसूत्रम् मुक्तिबलिदानिनाञ्च निष्कलुषचरित्रं संभवतः समे वयं वर्तमानं संवलय्य न जिजीविषामः भविष्यमभिलक्ष्य न च दिदृक्षामः न जिजीविषामः। अयि सहृदयाः विद्वांसः अद्य उज्जयिनीस्थ कालिदास संस्कृत अकादमी माध्यमेन समायोजिते कवि समवाये वेब माध्यमेन अहं स्वकवितां प्रस्तौमि। सखे वसन्ते इत्याख्याम्। कुञ्जाद्रुमालिलसिताः परिराजमानाः प्रत्यग्रपत्रनिकरैर्भरिताद्रुमास्ते कुञ्जाद्रुमालिलसिता परिराजमानाः प्रत्यग्रपत्रनिकरैर्भरिताद्रुमास्ते पत्राणि पल्लवकुलैर्वलितान्यजस्रं कम्रञ्च पल्लवकुलं सकलं वसन्ते कम्रञ्च पल्लवकुलं सकलं वसन्ते काव्यञ्च कास्ति सरसन्नवकल्पनाभिर्भान्ति प्रसन्नवचनैः किल कल्पनास्ताः भाति प्रसन्नवचनं कविभावनाभिर्भावा विभान्ति रुचिरा च चिरं वसन्ते भावा विभान्ति रुचिरा च चिरं वसन्ते नित्यं विभाति कविता कवि कालिदासे नित्यं विभाति कविता कवि कालिदासे विभ्राजते च तुलनात् ध्वनि कालिदासः साम्यं विभाति चयने मधुरोपमायाः कम्रोपमा विजयते विकचे वसन्ते कम्रोपमा विजयते विकचे वसन्ते काव्येषु भाति रुचिरं सरसञ्च नाट्यं नाट्येषु भाति विदितं वनकन्यया तत् शाकुन्तलं मृदुगिरा रचितं प्रसिद्धं तत्रापि भाति ललिता च लता वसन्ते तत्रापि भाति ललिता च लता वसन्ते चित्तं प्रसादयति चारुचरित्रकाव्यं चित्तं प्रसादयति चारुचरित्रकाव्यं काव्यं विकासयति चित्रविचित्रभावं काव्यं विकासयति चित्रविचित्रभावं भावः प्रकाशयति चित्तगतं विकारं वृद्धिं च याति विकृतिर्हि सदा वसन्ते वृद्धिं च याति विकृतिर्हि सदा वसन्ते उक्तिर्नवा प्रकटिता च तनोति हर्षं हर्षो नवः समुदितश्च करोति तृप्तिं तृप्तिर्नवा वितनुते च मनोविकारं तृप्तिर्नवा वितनुते च मनोविकारं हन्त हन्त विकृतिश्च नवे वसन्ते हन्त हन्त विकृतिश्च नवे वसन्ते वक्रोक्तिसिक्तरचना हि सुखं विधत्ते सौख्येन यान्ति कवयश्च चिरं प्रसत्तिम् एषा प्रसत्तिरनुकूलपरिस्थितिं वा
लब्ध्वा करोति कविताञ्च नवे बसन्ते लब्ध्वा करोति कविताञ्च नवे बसन्ते सत्त्वातिरेकसमये हि यदा कवीन्द्राः लोके लसन्ति विकसन्ति नवैर्विभावैः हृद्या नवीनरचना च तदा प्रसन्ना रूपं नवं धरति साधु सखे बसन्ते रूपं नवं धरति साधु सखे बसन्ते शब्दार्थ रीति रसभाव विभावजुष्टा वक्रोक्ति सूक्ति सदलंकृति वृत्ति हृष्टा माधुर्य सुंदर प्रसन्न पदालिपुष्टा क्रोडीकरोति कविता च कविं वसन्ते क्रोडीकरोति कविता च कविं वसन्ते पूजन्ति कुञ्जविटपेषु वसन्तदूताः गुञ्जन्ति पुष्पकलिकासु च चञ्चरीकाः गायन्ति गीतिकविताभिरहो कवीन्द्रा मत्ता भवन्ति भुवनेषु न के बसन्ते मत्ता भवन्ति भुवनेषु न के बसन्ते स्वर्गे सुरा नृपतयश्च वसुन्धरायां स्वर्गे सुरा नृपतयश्च वसुन्धरायां ग्रामे कृषिवलकुलाश्च वने मृगेन्द्राः पुष्पेषु भृङ्गवनिताश्च लताश्च कुञ्जे गायन्ति सम्प्रति हसन्ति मुदा वसन्ते गायन्ति सम्प्रति हसन्ति मुदा वसन्ते ग्रामे रसालबिटपेषु च मञ्जरिस्थो भृङ्गः परागरसपान विमग्नचित्तः सुप्तेषु कोकिलकुलेषु सुखेन मत्तः भृङ्गाङ्गनासु रमते च मुदा वसन्ते भृङ्गाङ्गनासु रमते च मुदा वसन्ते वल्लीषु मग्नहृदया हि महीरुहाये युक्ता वने सह पिकैश्च कुलायलुप्तैः नृत्यन्ति विद्रुमसमान नवीनपत्रैः नृत्यन्ति विद्रुमसमान नवीनपत्रैः भावं प्रदर्श्य विविधं खलु ते वसन्ते भावं प्रदर्श्य विविधं खलु ते वसन्ते यो यस्तरङ्गलुलितं च मनोहरं वा विश्वं विहाय विपिने तु तपो विधत्ते यो यस्तरङ्गलुलितं च मनोहरं वा विश्वं विहाय विपिने तु तपो विधत्ते चित्ते निवेश्य हरिमूर्तिमहो प्रसन्नां किं तस्य विषयेषु मनो वसन्ते किं तस्य विषयेषु मनो वसन्ते हे कृष्ण मे मनसि साधु करोतु वासं वंशी विभूषित करेण करं गृहीत्वा पापानि काय सुलभानि जवेन हित्वा कृत्वा कृपामतितराञ्च नवे बसन्ते कृत्वा कृपामतितराञ्च नवे बसन्ते। धन्यवादः। कालिदास संस्कृत अकादम्याः एतस्मिन् वासन्तिके संस्कृत कवि समवाये एकां वसन्तगीतिम् आदाय अहमपि उपस्थितः। आदौ समवाये समवेतान् सर्वान् अपि कवीन्द्रान् नौमि। वसन्ते निखिलं वरं विचित्रं
वसन्ते निखिलं वरं विचित्रं द्वारं द्वारं वितरति वायुः द्वारं द्वारं वितरति वायुः सम्मोहनमन्त्रं वसन्ते निखिलं वरं विचित्रं द्वारं द्वारं वितरति वायुः सम्मोहनमन्त्रं वसन्ते निखिलं वरं विचित्रम्। अग्रे कुसुम कोमला वर्णं कान्तं रम्यं रङ्गवितानं कुसुम कोमला वर्णं कान्तं रम्यं रङ्गवितानं मदिरोमलयो मन्दं तनुते प्रीतिपुराणविधानं मदिरोमलयो मन्दं तनुते प्रीतिपुराणविधानं मनसि लिख्यते मौनभासया मनसि लिख्यते मौनभासया कामरहस्य पवित्रं वसन्ते निखिलं वरं विचित्रं मनसि लिख्यते मौन भासया कामरहस्य पवित्रं वसन्ते निखिलं वरं विचित्रं द्वारं द्वारं वितरति वायुः सम्मोहन मन्त्रं वसन्ते निखिलं वरं विचित्रम्। अन्यत् वसन्ते किं किं पश्यति कविः चञ्चलमधुपो नृत्यं गायति प्रेमगानमधुरं चञ्चलमधुपो नृत्यं गायति प्रेमगानमधुरं पीतसर्षपैर्हरितदुकूले पीतसर्षपैर्हरितदुकूले चारुलेखरुचिरं चारुलेखरुचिरं प्रीत्या मनसा पठति मञ्जरी प्रीत्या मनसा पठति मञ्जरी मदन प्रेम पत्रं वसन्ते निखिलं वरं विचित्रं प्रीत्या मनसा पठति मञ्जरी मदन प्रेम पत्रं वसन्ते निखिलं वरं विचित्रं द्वारं द्वारं वितरति वायुः सम्मोहन मन्त्रं वसन्ते निखिलं वरं
विचित्रम् इतोपि किञ्चित् रमणीवा काननं वनश्रीः कुरुते रुचिरं कान्तं रमणीव काननं वनश्रीः कुरुते रुचिरं कान्तं कुसुम शरासन सिद्धमनङ्गं धावति लसति दिगन्तं कुसुम शरासन सिद्धमनङ्गं धावति लसति दिगन्तं रसिकजनेभ्यः रतिसर्वस्वं रसिकजनेभ्यो रतिसर्वस्वं शिक्षयतीह सचित्रं वसन्ते निखिलं वरं विचित्रं रसिकजनेभ्यो रतिसर्वस्वं शिक्षयतीह सचित्रं वसन्ते निखिलं वरं विचित्रम् द्वारं द्वारं वितरति वायुः सम्मोहनमन्त्रं वसन्ते निखिलं वरं विचित्रम् अन्तिमं तावत् पुष्पैः फलैः समृद्धास्तरवः पद्मश्रिया शरांसि पुष्पैः फलैः समृद्धास्तरवः पद्मश्रिया शरांसि वसुन्धरा सौन्दर्यमण्डिता मुग्धानीव मनांसि वसुन्धरा सौन्दर्यमण्डिता मुग्धानीव मनांसि ऋतुराजस्य गमने मुग्धं ऋतुराजस्य गमने मुग्धं रम्यं सकलं क्षेत्रं वसन्ते निखिलं वरं विचित्रम् ऋतुराजस्यागमने मुग्धं रम्यं सकलं क्षेत्रं वसन्ते निखिलं वरं विचित्रम् द्वारं द्वारं वितरति वायुः सम्मोहनमन्त्रं वसन्ते निखिलं वरं विचित्रं निखिलं वरं विचित्रम् सर्वेभ्यः प्रणामाः धन्यवादाः। नमस्कार। कालिदास संस्कृत अकादमी के इस प्रतिष्ठापूर्ण आयोजन संस्कृत कवि समवाय में उपस्थित आप सभी को मेरा अभिवादन। इस कवि समवाय में मैं एक समसामयिक रचना होली गीत पर केंद्रित आप सबके समक्ष प्रस्तुत कर रहा हूँ। भगवान श्री महाकालेश्वर उज्जैनी में
अपने भूत गणों के साथ, माता हरसिद्धि के साथ, गढ़कालिका के साथ होली खेल रहे हैं। हमारे प्रभु की होली कैसी है, उस विलक्षणता का और उस मधुर दृश्य का इस गीत के माध्यम से आनंद लीजिए। मेरा गीत लोक धुन में उपनिबद्ध है। होली खेलति श्री महाकालः, होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। श्रीहर सिद्धि समेत हरे, श्रीहर सिद्धि समेत हरे। होली खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। गढ़कालिका गृहीत कपाला, गढ़कालिका गृहीत कपाला, देव्यवंतिका हस्तगुलाला, देव्यवंतिका हस्तगुलाला। क्रीडन्ति भूतगणाः, क्रीडन्ति करालाः, भूतगणाः क्रीडन्ति करालाः। श्रीमहाकालवने महाकालः, होलीं खेलति रे। होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। मिथो गुलालम् उड्डीयन्तः, मिथो गुलालम् उड्डीयन्तः, चिताभस्म सर्वत्र किरन्तः, चिताभस्म सर्वत्र किरन्तः। भैरवादयो गणाः सन्तः, भैरवादयो गणाः सन्तः। तैः सेव्यमानो महाकालः, होलीं खेलति रे। होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। श्रीहर सिद्धि, श्रीहर सिद्धि देवी मुखहासं, श्रीहर सिद्धि देवी मुखहासं। गढ़कालिका कपोल विकासं, गढ़कालिका कपोल विकासं। कुरुते कृत्वा मृदु परिहासं, कुरुते कृत्वा मृदु परिहासं। क्षिप्रालीर्हरिद्रास्नातः, होलीं खेलति रे। होलीं खेलति श्री महाकालः, श्रीहर सिद्धि समेत हरे। क्वचित् ताण्डवं क्वचिदपि लास्यं, क्वचित् ताण्डवं क्वचिदपि लास्यं। गीतं नृत्यं कुरुते हास्यं, गीतं नृत्यं कुरुते हास्यं। विजयश्रिया, विजयश्रिया यस्य लसदास्यं, विजयश्रिया यस्य लसदास्यं। तुलसीदास गीत महाकालः, होलीं खेलति रे। तुलसीदास गीत महाकालः, होलीं खेलति रे। होलीं खेलति श्री महाकालः, होलीं खेलति श्री महाकालः। श्रीहर सिद्धि समेत हरे। होलीं
खेलति श्रीमहाकालः श्रीहर सिद्धिसमेत हरे। धन्यवादः। नमः सभायै। कालिदास संस्कृत अकादम्यां लब्धप्रतिष्ठसदने संस्कृतकविसमवाये समुपस्थिताः मान्याः विद्वद्वरेण्याः विविधविद्याविचक्षणाः श्रोतारश्च, अद्य मया स्वकीयं यत् काव्यं श्राव्यते तस्य शीर्षकं वर्तते सर्वतः वसन्तः। भवन्तः जानन्त्येव प्रकृतौ यत् किमपि परिवर्तनं भवति तस्य प्रभावः प्राणिषु अवश्यं भवत्येव, किन्तु यावत् हृदये मनसि वा आनन्दानुभूतिः नास्ति तावत् बाह्यसौन्दर्यं नानुभूयते केनापि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः। ईदृशी स्थितिः यदा भवति तदा वसन्तानुभूतिः अपि जायते। तर्हि ईदृशाः भावाः एव अत्र अस्मिन् काव्ये मया संयोजिताः। अत्र 5 पद्यानि वर्तन्ते। प्रथमे पद्ये पुत्री पितरं प्रति कथयति यत् यदा मत्कृते समाजे ईदृशी स्थितिर्भवेत् चेत् वसन्तस्य होलिकोत्सवस्य च सर्वेपि वर्णाः मम कृते आनन्ददायकाः भवेयुः इति। पुनः अग्रे अन्येपि केचन जनाः स्वस्वभावान् प्रकटयन्ति। तर्हि इदानीं काव्यमाध्यमेन स्वभावान् प्रकटयामि। सर्वतः वसन्तः। पुत्री कथयति, पितः वर्ण सर्वोऽपि प्रेयो मदर्थम्, पितः सर्ववर्णोऽपि प्रेयो मदर्थम्, यदा स्नेहभाजा स्वतन्त्राश्च पुत्र्यः, यदा स्नेहभाजा स्वतन्त्राश्च पुत्र्यः, समाजे यदा निर्भयेण भ्रमेयुः, तदा भूयते सर्वतोऽयं वसन्तः, तदा भूयते सर्वतोऽयं वसन्तः। द्वितीये पद्ये मित्रं वदति, सखा मुक्तचित्तेन बुध्येत भावम्, सखा मुक्तचित्तेन बुध्येत भावम्, तदा मे मनः पुष्पितं जायते भोः, सखा मुक्तचित्तेन बुध्येत भावं, तदा मे मनः पुष्पितं जायते भोः, अभिन्नं तदा जायते चित्रमेतत्, बहिश्चापि राजेत्यदन्ते वसन्तः, बहिश्चापि राजेत्यदन्ते वसन्तः। अग्रिमे पद्ये गुरुः स्वभावान् प्रकटयति। सः कदा वसन्तम् अनुभवति इति। विनम्राश्च शिष्या सदा श्रद्दधाना, विनम्राश्च शिष्या सदा श्रद्दधाना, यदा ज्ञानमार्गे प्रवृत्ताः भवेयुः, मुदा मानसां शारदां पूजयेयुः, तदा जायते सार्थकोऽयं वसन्तः, तदा जायते सार्थकोऽयं वसन्तः। चतुर्थे पद्ये कश्चित् निर्धनः धनपतिं वदति, धनेश त्वमेकां शृणु प्रार्थनेयम्, धनेश त्वमेकां शृणु प्रार्थनेयम्, यशश्चार्जयस्व प्रभूतं हि दत्त्वा, यशश्चार्जयस्वं प्रभूतं हि दत्त्वा, यदानन्दिताः बान्धवाः निर्धना मे
कुटीरे वसन्तश्च हर्म्ये वसन्तः कुटीरे वसन्तः च हर्म्ये वसन्तः सर्वत्र वसन्तः भवतु कुटीरे अपि अट्टालिकासु अपि। अन्ते पञ्चमे पद्ये सर्वेपि प्राणिनः ईश्वरं प्रार्थयन्ति। वयं प्रार्थयामः महाकालमीशम् वयं प्रार्थयामः महाकालमीशम् क्षमा प्रेम शान्तिश्च लोके जयेयुः क्षमा प्रेम शान्तिश्च लोके जयेयुः न दुःखं न रोगः न द्वेषो न क्लेशः चिरं वर्धतां वन्दनीयः वसन्तः न दुःखं न रोगः न द्वेषो न क्लेशः चिरं वर्धतां वन्दनीयः वसन्तः चिरं वर्धतां नित्यभद्रं वसन्तः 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 वसन्तः। धन्यवादाः। साम्प्रतं वृषभानां महत् कष्टं विद्यते यतोहि सर्वं कृषिकार्यं ट्रेक्टर् यन्त्रेण भवति। अतः मया एकं वृषभाष्टकं लिखितं तदेव प्रस्तूयते। वाच प्रतीको वृषभो ययासीत् पुनर्बुधः पुङ्गव इत्यभीक्ष्य यन्त्राश्रितायां च कृशौ गतायां सताड्यमानो अथवा विभक्ष्य यावन्त आवान्त्यवनौ विधेनवः तावन्त एवात्र तदीयवत्सा कृशौ न लग्ना अत एव तेषां पुत्रस्थितिः स्यादिति चिन्तनीयम्। कृशौ सहाया किल पूर्वकाले कृषिबलास्ते न हि पालितास्ते यन्त्रैर्शीघ्रं सकलं स्वकार्यं सम्पाद्यते तेन वृषारभसास्ते वत्सं प्रजातं ह्यवलोक्य खिन्ना गोपालका अल्पदिनानि यावत् रक्षन्ति तं हन्ति ततस्त्यजन्ति वनेऽथवा व्याधकृतैर्पयन्ति। ये जीवितास्ते कृषिभूमिभागे गोधूमधान्यादिविनाशलग्ना कृषिबला आक्रमणेन तेषाम् अङ्गैरिभङ्गा विकृता भवन्ति। ऋजुस्वभावा निशितस्करेभ्यो धृताश्च ते यान्ति यमस्य लोकम् आरक्षिणो लब्धधनाश्च मार्गे यजन्ति तान् हन्तव्यवधाय नित्यम्। शाण्डाश्च स्वस्था च भयङ्कराये ककुद्मयास्ते कृषभूमिलग्ना कृषञ्च खादन्ति भयाद्विमुक्ता हुङ्कारयुक्ता जनयन्ति भीतिम्। हे कृष्ण गोपाल समेत त्वदीया प्रताड्यमाना खलु वत्सकास्ते वृषाङ्कशम्भो तव वाहनोऽयं कष्टे स्थितो रक्षतु देव शीघ्रम्। एका प्राक्तनी कविता प्रस्तूयते राष्ट्रेकतां कण्ठा विधीयतां कलज्जलिका वर्तते एषा। न भारतं विकीर्यतां राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे। एहि सत्वरं भारतीय चत्वरं जाति वर्गभेद भावना न दीयतां न भारतं विकीर्यतां सखे। राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे। हिमवतो विशालता काश्मीरवालता
कन्यकाश्रियशिलापदं च त्रायतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे धर्मधारणे सुखाय सर्ववर्गवर्धनाय भारतीयतैव सर्वतो वगायतां भारतीयतैव सर्वतो वधार्यतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे राष्ट्रभेदमर्दनेन सर्वसौख्यवर्धनेन राष्ट्रभेदमर्दनेन सर्वसौख्यवर्धनेन विश्वबन्धुतासु संगतामयीयतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे वित्तहीनरक्षणेन तत्तु जातिमन्तरेण योग्यतैव केवलं सदा समीयतां न भारतं विकीर्यतां सखे योग्यतैव केवलं सदा समीयतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे स्वध्वजं त्रिवर्णकं तत्समैकचक्रकं वर्णमेलनाय सादरं विलोक्यतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे पृथग् राष्ट्रयाचनं स्वीयभाग्यनाशनं पृथग् राष्ट्रयाचनं स्वीयभाग्यनाशनं जाह्नवीं विहाय कूपतो न तुष्यतां जाह्नवीं विहाय कूपतो न तुष्यतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे प्रान्तवादवर्जनाय राष्ट्ररागरञ्जनाय सर्वसम्मतं विसंस्कृतं निधीयतां न भारतं विकीर्यतां सखे राष्ट्रैकता न खण्डिता विधीयतां न भारतं विकीर्यतां सखे इत्यलं धन्यवादः। गतिरनुदिनमपरा सदैव गगनं दैवधरा जीवनगतिरनुदिनमपरा सदैव गगनं दैवधरा जीवनगतिरनुदिनमपरा सदैव गगनं शैवधरा जीवन गतिरनुदिनमपरा